अथ एकषष्टितम् सर्गः ततः सद्दारुणं कर्म दुष्करं साहसात् कृतम् अचचक्षे मुनेः सर्वं सूर्यानुगमनं तथा भगवन् प्रणयुक्तत्वात् लज्जया व्याकुलेन्द्रियः परिश्रान्तो न शक्नोमि वचनं प्रतिभाषितुम् अहं चैव जटायुश्च सङ्कर्षादर्पमोहिता आकाशं पतितौ वीरौ जिज्ञासं तौ पराक्रमं कैलासशिखरे बद्ध्वा मुनीनाम् अग्रतर्पणं रभिः स्वादनुयातव्यो यावदस्तं महागिरिम् अथावां युगपत्प्राप्तौ अपश्यावमहीतले रथचक्रप्रमाणानि नगराणि पृथक् पृथक् कचिद्वाधित्रकोशां च ब्रह्मकोशां च शुश्रुवः गायन्तीश्चाङ्गन बह्विक् पश्यावो रक्तवाससः तूर्णम् उत्पत्य चाकाशम् आदित्यप्रथमाश्रितौ आवाम् आलोकया वक्तत्वनं सात्वलसन्निभम् उपलैरिव सञ्चन्ना दृश्यते भूःशिलोश्चयैः अपगाभिश्च संवीता सूत्रैरिव वसुन्धरा हिमवां चैव विन्ध्यश्च मेरुश्च सुमहान्नगः भूतले सम्प्रकाशान्ते नागा इव जलाशये तीव्रक्स्वेधश्च केधश्च भयं चासीत् तदा वयोः समाविशति मोहश्च तमो मूर्छा च दारुणा न विद्विज्ञायते यां यां नाज्ञेयी न च वारुणी युगान्ते नियतो लोके हतो दग्ध इवाग्निना मनश्च मे हतं भूयक् सन्निवर्त्यतु संश्रयं यत्नेन महता क्यस्मिन् पुनः सन्धाय चक्षुषी यत्नेन महता भूयो रविः समवलोकितः तुल्यक् पृथ्वी प्रमाणेन भास्करः प्रतिभातिनौ जटायुर्मम् अनपृश्चग्निपपातमहीं पततः तं दृष्ट्वा तूर्णमाकाशात् आत्मानं मुक्तवानखम् वक्षाभ्यां च मया गुप्तो जटायुर्न प्रदह्यते प्रमादत्तत्र निर्दग्धक् पतन् वायुपदादघम् आसङ्केतं निपतितं जनस्थाने जटायुषम् अहं तु पतितो विन्ध्ये दग्धपक्षो जडीकृतः राज्ये नखीनो भ्रात्रा च पक्षाभ्यां विक्रमेण च सर्वथा मत्तुमेवेश्चन् पतिष्ये शिखराद्गिरेः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धकाण्डे एकषष्टितमः सर्गः।